तस्या विद्याद्वितय सचिवस्य प्रभवतो विवर्ता यस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्। ब्रह्मात्मैकत्वविज्ञानं संपदादिरूपं न इति ह्यस्तने पाठे अस्माभिः विस्तरेण चिन्तितम्। किन्नाम संपदुपासनं, किंच प्रतीकोपासनम् इत्येतत् सर्वं विविच्य ज्ञातमासीत्। किञ्चिदिव स्मारयित्वा अद्यतनं विषयं प्रविशामि, यतो हि संगतः विषयः वर्तते। ह्यः सर्वांशेन समाप्तिः न जाता आसीत्, अतः किञ्चित् स्मारयित्वा अग्रिमं विषयं प्रविशामः। तत्र संपदुपासनम् अध्यासः विशिष्टक्रियायोगनिमित्तं वा उपासनं विधित्सितम् अस्ति वेदान्तेषु इति पूर्वपक्षिणा उक्तम् आसीत्। अस्मिन् पक्षत्रये अपि इदं यत् उपासनं वर्तते, आत्मनः उपासनम्, आत्मविषयकम् उपासनम्, इदं प्रधानकर्म अथवा अर्थकर्म इति उच्यते। इत्युक्ते एतादृशं कर्म अपूर्वद्वारा फलं प्रति कारणं भवति इति आशयः। प्रधानं कर्म इत्यस्य कोऽभिप्रायः? अपूर्वद्वारा फलजनकं भवति इति आशयः। इदानीं संपदुपासनं वा भवतु, अध्यासः वा भवतु, विशिष्टक्रियायोगनिमित्तम् उपासनं वास्तु, पक्षत्रयेपि आत्मा द्रव्यं गुणीभूतः, कर्म तु प्रधानम् इति स्थितिः। चतुर्थः एकः पक्षः आसीत्, आत्मनः संस्कारार्थम् आत्मदर्शनं विधीयते इति। आत्मनः संस्कारार्थम् आत्मदर्शनम्, आत्मोपासनं विधीयते। इत्युक्ते आत्मोपासनम् अनुष्ठीयते चेत् आत्मनः संस्कारो जायते, संस्कृतः आत्मा अन्यत्र विनियुज्यते। तदानीम् इदं यद् दर्शनं भवति तद् गुणकर्म, प्रधानकर्म न। इत्युक्ते आत्मनः संस्कारार्थं खलु आत्मदर्शनम्, आत्मोपासनम् अनुष्ठितं। तर्हि आत्मोपासनस्य किं फलम्? अपूर्वद्वारा अन्यत् किञ्चित् फलं न, किन्तु आत्मनः संस्कारः एव फलम्। तादृशसंस्कारेण युक्तः आत्मा, संस्कृतः आत्मा अन्यत्र क्रतोः अङ्गं भवति इति चतुर्थः पक्षः आसीत्। संस्कारो वा आत्मनः दर्शनं विधीयते, तदानीम् इदं दर्शनं गुणकर्म भवति, प्रधानकर्म न भवति, अपूर्वद्वारा फलजनकं न भवति। किन्तु आत्मदर्शनम् अनुष्ठीयते चेत् आत्मनः संस्कारो जायते, स च संस्कृतः आत्मा कृत्वङ्गतया विनियुज्यते इति स्थितिः। चतुर्थे पक्षे विशेषेण चर्चा कर्तव्या अस्ति, यतो हि भाष्यकारैः इदं वैलक्षण्यं नैव सूचितम् अस्ति, किन्तु भामतीकाराः विस्तरेण एतद् उपपादयन्ति। पश्यन्तु, अस्माभिः ह्यः एकम् उदाहरणं दृष्टमासीत्। द्वौ पुरोडाशयागौ अव्यवधानेन अनुष्ठीयेते चेत् जामिता इति कश्चित् दोषो भवति। तद्दोषवारणार्थं किं क्रियताम्? उपांशुयाजमन्तरा यजति इति वाक्यविहितं कर्म द्वयोः पुरोडाशद्रव्यकयागयोः मध्ये अनुष्ठीयताम् इति मीमांसकैः निर्णीतम्। अयं यः उपांशुयागः वर्तते, तत्र द्रव्यं किम् इत्युक्ते आज्यम् इति निर्णीतं वर्तते। तर्हि आज्यस्य संस्कारः अपेक्षितः। तदर्थम् आज्यसंस्कारः केन कर्मणा भवति इत्युक्ते
आज्यावेक्षणम् इति संस्कारस्य नाम। पत्न्यवेक्षितम् आज्यं भवति इति वाक्यविहितं यत् आज्यावेक्षणं तेन आज्यं संस्कृतं भवति। संस्कृतं तत् आज्यं उपांशुयागे विनियुज्यते अंगत्वेन इति स्थितिः। तद्वत् आत्मदर्शनेन इत्युक्ते आत्मोपासनेन आत्मा संस्कृतो भवति। स च संस्कृतः आत्मा कर्ता भवति क्रतुषु। तर्हि कर्तृत्वेन आत्मनः क्रत्वङ्गत्वं वर्तते, अतः आत्मनः संस्कारः अपेक्षितः, स च संस्कारः उपासनेन क्रियते इति तत्र दृष्टान्तदार्ष्टान्तिकभावः विवक्षितः आसीत्। एतद्बोधिकाः पङ्क्तयः मया पठ्यन्ते, अनन्तरम् अग्रिमम् इत्युक्ते अस्य खण्डनं द्रष्टव्यमस्ति। एतावता पूर्वपक्षः समाप्येत, ततः परं खण्डनं चिन्तनीयम् अस्माभिः। पश्यन्तु पेज नंबर 123। यथा दर्शपूर्णमासप्रकरणे पत्न्यवेक्षितमाज्यं भवति इति समाम्नातं, प्रकरणिना च गृहीतम् उपांशुयागाङ्गभूत आज्य द्रव्य संस्कारतया अवेक्षणं गुणकर्म विधीयते। एवं कर्तृत्वेन क्रत्वङ्गभूते आत्मनि आत्मा वा अरे द्रष्टव्यः इति दर्शनं गुणकर्म विधीयते। यैस्तु द्रव्यं चिकीर्ष्यते गुणस्तत्र प्रतीयेत इति न्यायात्। अत आह एतावत्पर्यन्तं चतुर्णामपि प्रकाराणां निरूपणं कृतं। तत् खण्डनं भगवत्पादैः किं क्रियते इत्युक्ते चतुर्णामपि मिलित्वा एकं खण्डनम् इत्युक्ते खण्डनयुक्तिः समाना वर्तते चतुर्णामपि पक्षाणां खण्डनार्थम्। का सा युक्तिः इत्युक्ते पदसमन्वयस्य पीडा स्यात्। भवदुक्तप्रकारेण सम्पदुपासनमत्र विधीयते, संस्काराख्यं गुणकर्म विधीयते इत्येते पक्षाः स्वीक्रियन्ते चेत् का हानिः? तात्पर्यं प्रकारान् अन्यस्मिन् अर्थे निर्धारितं वर्तते खलु तात्पर्यग्राहकैः लिङ्गैः, तस्य पीडा स्यात्। पदसमन्वयः पीड्येत इति भाष्यकारैः लिखितं। पश्यन्तु इत्यत आह न चेदं ब्रह्मात्मैकत्वविज्ञानमिति। कुतः? सम्पदादिरूपे हि ब्रह्मात्मैकत्वविज्ञाने इति। अत्र मूलवाक्यं किमस्ति? सम्पदादिरूपे हि ब्रह्मात्मैकविज्ञाने अभ्युपगम्यमाने तत्त्वमसि अहं ब्रह्मास्मि अयमात्मा ब्रह्म इत्येवमादीनां वाक्यानां ब्रह्मात्मैकत्व वस्तु प्रतिपादन परः पदसमन्वयः पीड्येत इति भगवत्पादैः साक्षादुत्तरम् उक्तम्। अस्मिन् स्थले भामतीकारैः कश्चित् विचारः क्रियते, शुद्धः मीमांसकानां विचारः। पक्षचतुष्टयम् उक्तं किल, तत्र चतुर्थस्य पक्षस्य उत्थितिरेव नास्ति इति प्रथमतः भामतीकाराः निरूपयन्ति। चतुर्थस्य पक्षस्य उत्थितिः एव नास्ति इत्युक्ते क्रत्वङ्गभूतस्य आत्मनः संस्कारार्थं तत्र आत्मदर्शनं विधीयते इति अयं पक्षः नैव उत्तिष्ठति। एतादृशः पूर्वपक्षः नैव कर्तव्यः आसीत्। तस्य खण्डनम् अत्यन्तं सरलं वर्तते इति वदन्ति। कथम् इत्युक्ते दृष्टान्तभागः समीचीनः अस्ति, दार्ष्टान्तिके तावत् इदं न सम्भवति इति प्रथमतः ज्ञातव्यम्। दृष्टान्तः कः? उपांशुयागस्य अङ्गभूतम् आज्यं वर्तते, तस्य आज्यस्य संस्कारार्थम् आज्यावेक्षणम् इति किञ्चित् गुणकर्म विधीयते इति उक्तं किल। तत् सर्वांशेन सम्यक् अस्ति, किन्तु दार्ष्टान्तिकेपि तथा इति यदुक्तं तत्र कश्चित् क्लेशः अस्ति। कः क्लेशः इत्युक्ते आज्यस्य क्रतुशेषत्वं क्रत्वङ्गत्वं प्रमाणेन निर्णीतं वर्तते, आत्मनः क्रत्वङ्गत्वं कथं निर्णीतम्? आत्मनः क्रत्वङ्गत्वं निर्णीयते चेत् आत्मनः संस्कारार्थं दर्शनादिकं विधीयते इति वक्तुं शक्येतापि, किन्तु आज्यस्य यथा क्रत्वङ्गत्वं प्रकरणप्रमाणेन वा अन्येन केनचित् प्रमाणेन निर्णीतं वर्तते, तद्वत् आत्मनः क्रतुशेषत्वं क्व निर्णीतं, केन प्रमाणेन निर्णीतं, कथं निर्णीतम् इति प्रश्नः वर्तते एव। पश्यन्तु पंक्तिं पठामि।
किञ्चित् क्लेशः स्यात्, किन्तु मीमांसकानां विचारः द्विवारं त्रिः चतुः पञ्च कृत्वा श्रूयते चेत् अवगन्तुं शक्येत कदाचित्। पश्यन्तु, दर्शपूर्णमासप्रकरणे हि समाम्नातम् आज्यावेक्षणं तदङ्गभूत आज्यसंस्कारः इति युज्यते। पश्यतु, दृष्टान्तः युज्यते इति उक्तम्। अंगभूतस्य आज्यस्य संस्कारार्थम् आज्यावेक्षणं विधीयते। इदं च एकं गुणकर्म भवति इति त्वया यदुक्तं तत् साधु। आत्मनः अपि संस्कारार्थं दर्शनं विधीयते इति यदुक्तं तत्तु असाधु। किं वैलक्षण्यमस्ति इत्युक्ते दृष्टान्ते आज्यस्य कृत्वङ्गत्वं प्रमाणेन सिद्धं वर्तते। आत्मनः अंगत्वं ज्ञापयितुं किमपि प्रमाणं नोपलभ्यते। अतः कथम् आत्मनः कृत्वङ्गत्वं निर्णीतं, तदभावे च कथम् आत्मनः संस्कारार्थं दर्शनं विधीयते इति त्वया आघोषः क्रियते इति आशयः अस्ति सिद्धान्तिनां। पश्यन्तु, दीर्घा पङ्क्तिः वर्तते, क्षम्यतां, प्रथमा पङ्क्तिः ह्रस्वा एव अस्ति, अनन्तरं दीर्घा पङ्क्तिरेका आयाति। न च आत्मा वा अरे द्रष्टव्यः इत्यादि कस्यचित् प्रकरणे समाम्नातं पत्न्यवेक्षितमाज्यं भवति इति तु दर्शपूर्णमास प्रकरणे समाम्नातं वर्तते। अत्र आत्मा वा अरे द्रष्टव्यः इति यत् दर्शनं विवक्षितम् अस्ति तत् कस्मिंश्चित् प्रकरणे, क्रतु प्रकरणे पठितं वाक्यं वा इदं, कस्यचिदपि प्रकरणे न पठितं। तर्हि आत्मनः कृत्वङ्गत्वं केन प्रमाणेन त्वया गृहीतमस्ति? प्रमाणमेव नास्ति इति ब्रूमः इति आशयः। आत्मा वा अरे द्रष्टव्यः इत्यादि कस्यचित् प्रकरणे न समाम्नातम् इति एका युक्तिः। एतदुपरि पूर्वपक्षी वदति कस्यचित् प्रकरणे पठितं चेदेव कृत्वङ्गत्वं भवति इति नियमो नास्ति। अनारभ्याधीतं किंचित् वचनम् अस्ति चेदपि तेन वचनेन अंगांगी भावः अवगन्तुं शक्यते। तथा हि कस्मिंश्चित् प्रकरणे पठितं चेत् तस्मिन् प्रकरणे यो यः अंशः विवक्षितः अस्ति तेन सह अस्य एतद्वाक्य प्रतिपाद्यस्य अर्थस्य कश्चित् सम्बन्धः अस्ति इति तु स्थूलमतिभिः अपि अवगन्तुं शक्यते। तत्र क्लेशो नास्ति। किन्तु अनारभ्याधीतं किंचित् वचनं वर्तते। इदं पारिभाषिकं पदं मीमांसकैः बहुवारं प्रयुज्यते। अनारभ्याधीतम् इत्यस्य कोऽर्थः? किंचित् प्रकरणमधिकृत्य न विहितम् इत्यर्थः। कस्यचित् प्रकरणे विहितं चेत् आरभ्य अधीतं। प्रकरणं कस्यचित् प्रकरणम् आरब्धमस्ति, तत्र इदम् अधीतं वर्तते। किन्तु अनारभ्याधीतम् इत्युक्ते कस्यचित् प्रकरणे न पठितं, प्रकरणं नास्ति, कश्चित् सन्दर्भो न वर्तते, अस्मिन्नेव सन्दर्भे अस्य अन्वयः इति नास्ति। अनारभ्याधीतं किञ्चित् वर्तते। तत्र तु तत्रापि मीमांसकानां निकटे तादृशमेकं स्थलं, सुष्ठु स्थलं वर्तते यत्र अंगांगी भावः निर्णेतुं शक्यते वाक्यप्रमाणेन। पश्यन्तु, यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति इति किञ्चित् वचनम्। अनेन वचनेन नाम अत्र पर्णमयी जुहुः भवति। जुहुः इति कस्यचित् पात्रस्य नाम। यज्ञानुष्ठानावसरे एकः पात्रविशेषः वर्तते यस्य नाम जुहुः इति। यस्य पर्णमयी जुहुः भवति न स पापं श्लोकं शृणोति इति वचनम् अस्ति। अत्र वाक्यप्रमाणेन पर्णतायाः जुह्वङ्गत्वं ज्ञायते, जुह्वोश्च कृत्वङ्गत्वं ज्ञायते। जुहुः कस्यचित् क्रतोः अङ्गं वा इत्युक्ते अव्यभिचरितक्रतुसम्बन्धो वर्तते। जुहुः इति पात्रविशेषः खलु, तस्य पात्रविशेषस्य अन्यत्र कुत्रापि उपयोगः एव नास्ति। तत् पात्रम् उपयुज्यते चेत् यज्ञादौ एव उपयुज्यते। तर्हि अव्यभिचरितक्रतुसम्बन्धः वर्तते। इदानीं पश्यन्तु, इदमपि एकं पारिभाषिकं पदम्। अव्यभिचरितक्रतुसम्बन्धः, व्यभिचरितक्रतुसम्बन्धः। अव्यभिचरितक्रतुसम्बन्धः इत्यस्य कोऽर्थः? नियमेन क्रतुना सह एव सम्बद्धं वर्तते चेत् तस्य वस्तुनः अव्यभिचरितक्रतुसम्बन्धः अस्ति इति व्यवहारः।
कदाचित् क्रतुसम्बन्धः अपि अस्ति, कदाचित् बहिः अपि अन्यत्रापि उपयोगः अस्ति चेत् अव्यभिचरितक्रतुसम्बन्धः न आयाति। पश्यन्तु पुनः प्रकृतं वदामि। किञ्चित् कस्मिंश्चित् प्रकरणे पठितं चेदेव अङ्गाङ्गी भावः अवगन्तुं शक्यते इति न, अनारभ्याधीतं वर्तते चेत् प्रकरणं मास्तु नाम तादृशस्थले, किन्तु अव्यभिचरितक्रतुसम्बन्धः अस्ति चेत् तत्र जुह्वाः क्रत्वङ्गत्वम् अवगन्तुं शक्यते एव। अव्यभिचरितक्रतुसम्बन्धः इत्यस्य अर्थः ज्ञातव्यः। क्रतुना सह नियमेन सम्बन्धः। कदाचित् सम्बन्धः अस्ति, कदाचित् सम्बन्धो नास्ति चेत् सः अव्यभिचरितः सम्बन्धः इति न उच्यते, व्यभिचरितः सम्बन्धः इति उच्यते। तद्वत् प्रकृते किमस्ति उदाहरणे इत्युक्ते जुह्वाः अव्यभिचरितक्रतुसम्बन्धः वर्तते। अतः कस्मिंश्चित् प्रकरणे न पठितं चेदपि जुह्वाः क्रत्वङ्गत्वम् अवगन्तुं शक्यते इति स्थितिः। सम्यक्। प्रकृते अस्माभिः सिद्धान्तिभिः उक्तमासीत् आत्मा वा रे द्रष्टव्यः इत्यादि वचनं कस्मिंश्चित् प्रकरणे समाम्नातमिति नास्ति। तर्हि कथं तत्र आत्मदर्शनम् इति संस्काररूपं कर्म इति कथं स्वीकर्तुं शक्यते? आत्मनः संस्कारार्थम् उपयुज्यते, आत्मा च कर्त्वङ्गं भवति इत्येतत् सर्वं प्रकरणे न पठितमस्ति खलु, तर्हि कथम् अवगन्तुं शक्यते इति प्रश्नः कृतः आसीत्। किन्तु पूर्वपक्षिणा किं प्रदर्शितम् इत्युक्ते प्रकरणे पाठः नास्ति चेदपि जुह्वाः क्रत्वङ्गत्वम् अव्यभिचरितक्रतुसम्बन्धः अस्ति इति कृत्वा यथा ज्ञायते तद्वदात्मनः अपि क्रत्वङ्गत्वं भवतु इति पूर्वपक्षः। तत्र समाधानं किं वक्तव्यम् इत्युक्ते आत्मनः कर्तृत्वेन क्रत्वङ्गत्वं त्वया पूर्वपक्षिणा उच्यमानमस्ति, किन्तु आत्मनः अव्यभिचरितक्रतुसम्बन्धो नास्ति। आत्मा आत्मनि कर्तृत्वम् इत्युक्ते वैदिकक्रियानिरूपितं कर्तृत्वमेव वर्तते वा? लौकिकीं क्रियां न करोति वा आत्मा? अन्यत्रापि तत्र आत्मा आत्मनः कर्तृत्वमस्ति। केवलं क्रतौ एव आत्मा कर्ता भवति इति नास्ति खलु। तर्हि अव्यभिचरितक्रतुसम्बन्धो न आयाति आत्मनः। अतः आत्मनः नाम आत्मा वा रे द्रष्टव्यः इति वचनम् अनारभ्याधीतं भवतु नाम, किन्तु अव्यभिचरितक्रतुसम्बन्धो नास्ति इति कृत्वा आत्मनः क्रत्वङ्गत्वं न निर्णेतुं शक्यते। आत्मनः क्रत्वङ्गत्वं नास्ति चेत् आत्मसंस्कारार्थं दर्शनं विधीयते इति तव वादः त्वया परित्यक्तव्यो भविष्यति। पश्यन्तु, इदानीं दीर्घा पङ्क्तिरस्ति, क्रमेण खण्डशः अर्थः अस्माभिः ज्ञातव्यः अस्ति। पङ्क्तिं पठामि। न च आत्मा वा अरे द्रष्टव्यः इत्यादि कस्यचित् प्रकरणे समाम्नातम्, न च अनारभ्याधीतमपि यस्य पर्णमयी जुहूर्भवति इति अव्यभिचरितक्रतुसम्बन्धजुहूद्वारेण जुहूपदं क्रतुं स्मारयत् वाक्येन यथा पर्णतायाः क्रतुशेषभावम् आपादयति एवम् आत्मा अव्यभिचरितक्रतुसम्बन्धः येन तद्दर्शनं क्रत्वङ्गं सत् आत्मानं क्रत्वर्थं संस्कुर्यात् इति। पश्यन्तु, समन्वये कोऽपि क्लेशो नास्ति। न च इति यद् आदौ आरब्धमस्ति तत् कुत्र अन्वेति इत्युक्ते एवम् आत्मा अव्यभिचरितक्रतुसम्बन्धवान् न च तत्र न च इत्यपेक्षितमस्ति। तदानीम् अर्थः स्पष्टो भवति। क्रमेण वदामि। अनारभ्याधीतम् एकं वचनमस्ति यस्य पर्णमयी जुहूर्भवति इति। अत्र जुह्वाः अव्यभिचरितक्रतुसम्बन्धः वर्तते। तर्हि जुहूपदं नियमेन क्रतुं स्मारयितुं शक्नोति। किमर्थमित्युक्ते एकसम्बन्धिज्ञानम् अपरसम्बन्धिनः स्मारकम् इति स्थितिः। जुह्वाः नियमेन क्रतुसम्बन्धः वर्तते चेत् जुहूपदं क्रतुं स्मारयितुं शक्नोति। अनन्तरं वाक्यप्रमाणेन पर्णतायाः जुह्वङ्गत्वं पर्णतायाः जुहूद्वारा तत्र क्रतुशेषत्वं वाक्यप्रमाणेन अवगन्तुं शक्यते। वाक्यप्रमाणेन अवगन्तुं शक्यते इत्युक्ते तत्र मीमांसकप्रक्रिया अनुसन्धेया अस्माभिः, तदिदानीं मया न उच्यते। एवमेव प्रकृतस्थलेपि अन्वयः कर्तव्यः चेत् आत्मनः अव्यभिचरितक्रतुसम्बन्धः अपेक्षितः, किन्तु सः नास्ति। अतः तद्दर्शनं क्रत्वङ्गं सत् आत्मानं क्रत्वर्थं संस्करोति इति नैव त्वया वक्तुं शक्यते इति स्थितिः।
इदं किमर्थम् उच्यमानमस्ति इत्युक्ते परमतात्पर्यं वदामि। आत्मदर्शनं संस्कारः, आत्मनः संस्कारः इति यदुक्तं तन्मतं नैव नैव उत्तिष्ठेत् इति स्थितिः। कुतः इत्युक्ते महान् दोषः अत्र अस्ति। आद्यं पक्षत्रयं कथञ्चित् पूर्वपक्षत्वेन उत्थाप्यते चेत् तस्य समाधानम् अपि कर्तुं शक्यते। चतुर्थस्तु पक्षः नैव वक्तव्यः आसीत्। येन ईषत् मीमांसा शास्त्रं ज्ञायते तेन अवश्यम् एतादृशः प्रश्नः न कर्तव्यः आसीत् खलु इति आशयः अस्ति भामतीकाराणां। ते तदेव वदन्ति। इदं तु दूषणं भाष्यकारैः कुतः न उक्तम् इत्युक्ते अत्यन्तं स्पष्टं किल। स्थूलमतिभिरपि इदं ज्ञातुं शक्यते इति कृत्वा भाष्यकारैः न उक्तम्। अहं तु अत्र स्मारयामि इति भामतीकाराः वदन्ति। भाष्ये यत् समाधानम् उक्तमस्ति तत्तु स्पष्टत्वात् न व्याख्यायते इति भामतीकाराः लिखन्ति। यत् भाष्ये न लिखितं तदत्र स्मारयितुम् इच्छन्ति। पश्यन्तु, तेन इतः परं यां पंक्तिं पठाम्यहं तत्र पंक्तिशोधनं वर्तते, कृपया परिष्कुर्वन्तु। वाक्ये तथापि इति आगतम् अस्ति, अतः आदौ यद्यपि इति अपेक्षितं। यद्ययम् इति जातमस्ति। पश्यन्तु, तेन यद्यप्ययम् इति परिष्कुर्वन्तु। यद्ययम् इति अस्ति, यद्यपि अयम् इति अपेक्षितं। तेन यद्यपि अयं विधिः तथापि सुवर्णं भार्यम् इतिवत् नियोगभंगेन प्रधानकर्मैव अपूर्वविषयत्वात् न गुणकर्म इति स्थवीयस्तया एतद्दूषणम् अनभिधाय सर्वपक्षसाधारणं दूषणम् उक्तं तत् अतिरोहितार्थतया न व्याख्यातम् इति लिखन्ति भामतीकाराः। पश्यन्तु, कृत्वा चिन्तया इयं पंक्तिः। वस्तुतः आत्मावारे द्रष्टव्यः इत्यत्र विधिर्नास्ति। संपद्रूपम् उपासनमपि न विधित्सितं वर्तते, अध्यासः अपि न विधित्सितः वर्तते, क्रिया विशेष योग निमित्तकम् उपासनम् अपि न विधित्सितं वर्तते। अत्र विधिः नास्त्येव। किन्तु इदानीं कृत्वा चिन्तया यदि अत्र विधिः अस्ति इति स्वीक्रियते, तथापि गुणकर्म इति तु न वक्तव्यं। आत्मनः संस्कारार्थं, कृत्वङ्गभूतस्य आत्मनः संस्कारार्थं तद्दर्शनं गुणकर्म एकं विधीयते इति तु अवश्यं न वक्तव्यम्। यद्यपि अयं विधिः इति स्वीकर्तव्यं त्वया, तथापि प्रधानकर्म इत्येव स्वीक्रियताम्। अपूर्वद्वारा मोक्षं जनयति इत्येव स्वीक्रियताम्, न तु आत्मनः संस्कारार्थं तद्दर्शनं विधीयते इति पंक्तेः अभिप्रायः। वस्तुतस्तु अत्र प्रधानकर्म अपि न विधित्सितम् अस्ति, गुणकर्म अपि न विधित्सितम् अस्ति इति तु स्मर्तव्यम्। पश्यन्तु, तेन यद्यप्ययं विधिः अभ्युपगम्य च इदमुच्यते कृत्वा चिन्ता इति वदन्ति। यद्यप्ययं विधिः तथापि सुवर्णं भार्यम् इतिवत् विनियोगभंगेन प्रधानकर्मैव अपूर्वविषयत्वात् न गुणकर्म इति। इदानीं सुवर्णं भार्यम् इत्यत्र का स्थितिः? भार्यम् इत्युक्ते धारणक्रिया अत्र विधित्सिता वर्तते। सुवर्णस्य धारणं विधित्सितं वर्तते। किन्तु सुवर्णस्य धारणं सुवर्णस्य संस्कारार्थं वा उत प्रधानकर्म वा? इदानीं सुवर्णस्य संस्कारार्थम् इति कथनस्य कोऽभिप्रायः इति सम्यक् विविच्य जानन्तु। सुवर्णस्य धारणं क्रियते चेत् सुवर्णं संस्कृतं भवति, तत् संस्कृतं सुवर्णम् अन्यत्र विनियुज्यते, अन्यत्र विनियोक्ष्यमाणस्य अवश्यं संस्कारः अपेक्षितः इति स्थितिः। तर्हि संस्काररूपं कर्म इदं सुवर्णस्य धारणम् इति यत् कर्म, तत् सुवर्णस्य संस्कारः इति उच्यते चेत् कोऽभिप्रायः? अनन्तरं सुवर्णस्य अन्यत्र अङ्गत्वेन विनियोगः कर्तव्यः अस्ति इत्यभिप्रायः। किन्तु तत्र मीमांसकैः उक्तमस्ति सुवर्णस्य धारणं सुवर्णसंस्कारार्थं न, किन्तु एकं प्रधानं कर्म अपूर्वद्वारा फलजनकं वर्तते इति मीमांसकैः तत्र निर्णीतं वर्तते। तद्वत् यथा तत्र तद्वदत्रापि इति वदन्ति। तेन यद्यप्ययं विधिः तथापि सुवर्णं भार्यम् इतिवत् विनियोगभंगेन प्रधानकर्मैव अपूर्वविषयत्वात् न गुणकर्म इति एतावत्पर्यन्तं जातम्।
अस्तु भाष्यकारैः किमर्थम् इदं दूषणं न उक्तम् अस्मिन् चतुर्थे पक्षे इत्युक्ते भामतीकाराः वदन्ति अतिस्थवीयस्तया इदम् अत्यन्तं स्पष्टम् अस्ति, अत्यन्तम् इदं समाधानम् अत्यन्तं स्थवीयः वर्तते, स्थूलमतिभिः अपि इदं ज्ञातुं शक्यते, अतः भाष्यकारैः न उल्लिखितम्। तैः तु पक्षचतुष्टये साधारणं दूषणम् उक्तमस्ति, तत् मया न व्याख्यायते यतोहि तत् अत्यन्तं सरलं वर्तते इति वदन्ति। अतिस्थवीयस्तया एतत् दूषणम् अनभिधाय इमं दोषम् अनुक्त्वा भाष्यकाराः किं कृतवन्तः, भाष्यकारैः किं कृतं, सर्वपक्षसाधारणं दूषणम् उक्तम्। तैः पक्षचतुष्टयस्यापि एकं कामन् समाधानं दत्तमस्ति, सर्वपक्षसाधारणं समाधानम् उक्तं, तत् अतिरोहितार्थतया न व्याख्यातम् इति एकः विचारः। तर्हि इदानीं न संपदादिरूपं नापि अध्यासरूपं नापि विशिष्टक्रियायोगनिमित्तं नापि संस्काररूपं चतुर्षु अपि पक्षेषु दोषः वर्तते इति भाष्यकारैः प्रतिज्ञातम्। किञ्च इतोपि एकं दूषणं वर्तते, तत्तु भाष्यकारैः लिखितं वर्तते, तद्वदामः इदानीं। किञ्च ज्ञानक्रियाविषयत्वविधानम् अस्य बहुश्रुतिविरुद्धम् इत्याह। विधिक्रियाशेषत्वम् आत्मनः भवतु इति यदुच्यमानम् अस्ति पूर्वपक्षिणा, तत्र बह्व्यः श्रुतयः निवारिकाः सन्ति। ज्ञानरूपाया क्रिया तादृशक्रियाविषयत्वम् आत्मनः अस्ति, एतादृशविधिक्रियाशेषत्वेनैव आत्मा शास्त्रेण समर्प्यते इति यत् पूर्वपक्षिणा उच्यते। पश्यन्तु, कोऽपि महान् अर्थः नास्ति अत्र। आत्मविषयकं ज्ञानं विधित्सितम् इति उच्यते खलु। यदा यदा विधीयते इति उच्यते तदानीं तद् ज्ञानम् उपासनात्मकम् इति ज्ञातव्यम्। आत्मविषयकं ज्ञानं विधीयते इत्यस्य आत्मविषयकं ध्यानं विधीयते। तर्हि ज्ञानम् इति एका क्रिया। ज्ञानं क्रिया इति किमर्थम् उच्यते इत्युक्ते मानसिक्रिया सा। जानाति इत्यत्र धात्वर्थः ज्ञानं वर्तते खलु, धात्वर्थत्वात् क्रियात्वव्यपदेशः युज्यते इति भावयामि। तर्हि आत्मविषयकं ज्ञानम् इति काचित् क्रिया, तस्यां क्रियायां विषयः कः, आत्मा। इदमेव उच्यते विधिक्रियाविषयः। विधिक्रिया इत्युक्ते ज्ञानरूपा क्रिया, तत्र विषयो भवति आत्मा। तर्हि विधिक्रियाविषयत्वम् आत्मनि वर्तते। तादृश विधिक्रिया विषयत्वेन रूपेणैव आत्मा शास्त्रेण समर्प्यते इति यत् उच्यते तदपि न संभवति। कुतः न संभवति? तत्रापि श्रुतिविरोधः आयाति। का श्रुतिः इति पश्यामः। किञ्च ज्ञानक्रियाविषयत्वविधानम् अस्य बहुश्रुतिविरुद्धम् इत्याह न च विधिक्रियेति। मूले किम् अस्ति? न च विधिक्रिया कर्मत्वेन कार्यानुप्रवेशः ब्रह्मणः। ब्रह्मणः कश्चित् कार्यसम्बन्धः अपेक्षितः। तर्हि विधिक्रियायां कर्मीभूतं भवति ब्रह्म। विधिक्रिया नाम उपासनं, तस्याम् उपासनायां विषयः ब्रह्म। ब्रह्मविषयिणी किल सा उपासना। तर्हि विधिक्रिया कर्मत्वं ब्रह्मणि अस्ति, अतः कार्यसम्बन्धः लब्धः। कार्यं नाम किम्? उपासनाजन्यं कार्यं, तत् स्मर्तव्यम्। तर्हि कार्यानुप्रवेशः ब्रह्मणः अपेक्षितः पूर्वपक्षिणां। कथं तैः उपपाद्यते इत्युक्ते विधिक्रिया कर्मत्वं ब्रह्मणि वर्तते, इत्थं कार्यानुप्रवेशो ब्रह्मणः अस्ति इति यदुक्तं तद् न संगच्छते। कुतः? श्रुतिं पश्यन्तु, किं वदति भगवती श्रुतिः। किं वदति इत्युक्ते केनोपनिषदि वर्तते, अन्यदेव तद्विदितादथो अविदितादधि ब्रह्म विदितं वा न इति उक्तं। तर्हि विधिक्रिया कर्मत्वं ब्रह्मणि अस्ति वा? नास्ति। तर्हि विधिक्रिया कर्मत्वेन रूपेण कार्यानुप्रवेशः ब्रह्मणा वक्तुं शक्यते वा? न वक्तुं शक्यते इति आशयः। पश्यन्तु, पङ्क्तिं पठामि। किञ्च ज्ञानक्रियाविषयत्वविधानम् अस्य बहुश्रुतिविरुद्धम् इत्याह न च विधिक्रिया इति। शङ्कते, इतः परं शङ्का।
पश्यन्तु एतावता यदुक्तं तस्य तात्पर्यं किम् आगच्छति? ज्ञानात्मिकाया क्रिया तस्याः क्रियायाः कर्म ब्रह्म न भवितुम् अर्हति। ज्ञान विषयत्वं ब्रह्मणि नास्ति, ब्रह्म विदितं न भवति इत्यस्य कोऽर्थः? ज्ञान विषयत्वं ब्रह्मणि नास्ति इति एतावता सिद्धान्तिना उक्तं। प्रमाणत्वेन श्रुतिरपि उपन्यस्ता वर्तते, अन्यदेव तद्विदितात् इति। तत् ब्रह्म विदितात् अन्यत् इत्युक्ते विदितं न विदितात् अन्यत्, तर्हि ज्ञान विषयत्वं ब्रह्मणः नास्ति इति खलु श्रुतेराशयः। तदानीं कः क्लेशः इत्युक्ते एका शङ्का अस्ति, यदि ब्रह्मणः ज्ञान विषयत्वं न संभवति तर्हि शास्त्रयोनित्वम् अपगतं किल? शास्त्रैकगम्यं ब्रह्म इति त्वया सम्यक् साधितमासीत्, शास्त्रेणैव प्रमाणेन ब्रह्म अधिगन्तुं शक्यते इति उक्त्वा इदानीं वदति ज्ञानविषयत्वं ब्रह्मणो नास्ति इति शङ्का क्रियते पूर्वपक्षिणा। पश्यन्तु, शङ्कते अविषयत्वे इति, अविषयत्वे ब्रह्मणः शास्त्रयोनित्वानुपपत्तिः इति प्रश्नः। ततश्च पश्यन्तु समीचीनमेकं वाक्यं, ततश्च शान्तिकर्मणि वेतालोदयः इति भावः। कोऽभिप्रायः इत्युक्ते वेतालस्य पीडा अस्ति कुत्रचित् गृहे, तस्य वेतालस्य शान्त्यर्थं किञ्चित् कर्म आरब्धं, तेन कर्मणा वेतालस्य शान्तिः खलु कर्तव्या, किन्तु तत्कर्म किं कृतवत्? वेतालस्य उदयं कृतवत्। तथा स्थितिः जाता अस्ति। शास्त्रम् आरम्भणीयम् इति अस्माभिः समर्थितम् एतावता महता प्रयासेन। शास्त्रम् आरम्भणीयम् इति समर्थनं कृत्वा इदानीं किमुच्यते? शास्त्रविषयत्वं तु ब्रह्मणा न आयाति, तर्हि शास्त्रं किमर्थम् आरम्भणीयम्? यदर्थं शास्त्रम् आरम्भणीयम् इत्युक्तं तदेव इदानीं न कर्तुं शक्यते, यतोहि ब्रह्मणः अविषयत्वं ब्रह्म विदितादन्यद् वर्तते। शान्तिकर्मणि वेतालोदयः, वेतालस्य शान्त्यर्थं यत् कर्म क्रियमाणमस्ति तेनैव कर्मणा वेतालस्य उत्पत्तिः कृता, न तु शान्तिः कृता। शास्त्रम् आरम्भणीयमिति उक्त्वा शास्त्रेण ब्रह्म विषयीकर्तुं न शक्यते इति उच्यते इति पूर्वपक्षः। शङ्कते अविषयत्वे इति, ततश्च शान्तिकर्मणि वेतालोदयः इति भावः। निराकरोति, निराकरणं सुलभम् अस्ति। अविद्याकल्पितभेदनिवृत्तिपरत्वाच्छास्त्रस्य इदम् इति अङ्गुल्या निर्दिश्य ब्रह्म न बोध्यते शास्त्रेण, किन्तु कल्पितो यः भेदः अस्ति तस्य निवृत्तिं करोति शास्त्रम् इति। निराकरोति न कुतः? अविद्याकल्पितभेदनिवृत्तिविषयत्वादिति अत्र स्मर्तव्यं। मूले भाष्ये अविद्याकल्पितभेदनिवृत्तिपरत्वाच्छास्त्रस्य इति अस्ति, किन्तु सर्वेषु पुस्तकेषु भामतीकारैः एतादृशं प्रतीकं गृहीतमस्ति, अविद्याकल्पितभेदनिवृत्तिविषयत्वादिति। तर्हि भाष्ये अपि पाठभेदः सम्भाव्यते भामत्यनुसारेण इति ज्ञातव्यम्। तथा च किं जातं? तस्य अभिप्रायः संक्षेपेण निरूप्यते। सर्वमेव हि वाक्यं न इदन्तया वस्तुभेदं बोधयितुम् अर्हति। सर्वं वस्तु तत्तद् असाधारण धर्म पुरस्कारेण वाक्येन बोधयितुं शक्यते वा? न शक्यते इति स्थितिः। ब्रह्म अपि तथैव इदन्तया वाक्येन बोधयितुं न शक्यते। कश्चित् प्रकारः तदर्थं समाश्रयणीयः वर्तते। सः प्रकारः कः इति अचिरादेव वक्ष्यन्ति। इदानीं तु प्रतिज्ञामात्रं। किं प्रतिज्ञातं? यत्किञ्चित् वस्तु भवतु, तत्र यः असाधारणधर्मो वर्तते सः सर्वोऽपि वाक्येन बोधयितुं शक्यते वा? इदमित्थम् इति अङ्गुल्या निर्दिश्य एवं बोधयितुं शक्यते वा? नैव बोधयितुं शक्यते। तदर्थम् एकम् उदाहरणं। न हि इक्षुक्षीरगुडादीनां मधुररसभेदः शक्य आख्यातुम्। इक्षोः अपि माधुर्यं वर्तते, क्षीरस्यापि माधुर्यं वर्तते, गुडस्यापि माधुर्यं वर्तते, किन्तु माधुर्याणाम् एतेषां परस्परं भेदोऽपि वर्तते। सः भेदः कीदृशः इति बोधयतु इत्युक्ते इदमित्थम् इति बोधयितुं शक्यते वा? वाक्येन न शक्यते, न शक्यते आख्यातुम्। एवम् अन्यत्रापि सर्वत्र द्रष्टव्यं। सर्वत्र इयमेव स्थितिः।
किंचित बोधयितुम् इष्टं चेत् तदर्थं वाक्यप्रयोगादिकं कुर्मः, किन्तु सर्वं शक्त्या वृत्त्या एव बोधयितुं शक्यते इति आग्रहः न कर्तव्यः। इदानीं वयं जानीमः यतो वाचो निवर्तन्ते, ब्रह्मबोधकं शक्तं पदं किमपि नास्ति, ब्रह्मणः प्रतीतिः लक्षणया एव भवेत् इति स्थितिः अस्ति। अतः सर्वत्रापि सर्वोऽपि अंशः असाधारणधर्मवत्तया वाक्येन इदमित्थम् इदन्तया अङ्गुल्या निर्दिश्य बोधयितुं शक्यते इति अभिमानः नैव कर्तव्यः। पश्यन्तु प्रकृते किमागतम् इत्युक्ते तेन प्रमाणान्तरसिद्धे लौकिके एव अर्थे यदा गतिः ईदृशी शब्दस्य तदा कैव कथा प्रत्यगात्मनि अलौकिके। भोः प्रत्यक्ष प्रमाणेन इत्युक्ते रसनेन्द्रियेण माधुर्यरसभेदः अनुभूयते इत्युक्ते तद्विषयक भेदविषयकं ज्ञानम् उत्पाद्यते, किन्तु शब्देन उच्यताम् इत्युक्ते शब्दः तत् कर्तुं न शक्नोति। तर्हि प्रमाणान्तरेण सिद्धे विषये अपि शब्दस्य एतावदेव सामर्थ्यमस्ति इत्यस्यां दशायां मानान्तरेण यत् ग्रहीतुमेव न शक्यते, शब्दैकगम्यं यत् तद्विषये किं शब्दः इदमित्थम् इति अङ्गुल्या निर्दिश्य बोधयेत्, नैव बोधयितुं शक्नोति इति कैमुतिकन्यायेन अत्र प्रत्यगात्मनः विषये वदन्ति। तेन प्रमाणान्तरसिद्धे लौकिके एव अर्थे यदा गतिः ईदृशी शब्दस्य यदा लौकिके अर्थे एव ईदृशी गतिः वर्तते, का कथा शब्दैकगम्ये ब्रह्मणि इति, तदा कैव कथा प्रत्यगात्मनि अलौकिके यः प्रत्यगात्मा लौकिकप्रमाणेन अवगन्तुमेव न शक्यते, तद्विषये शब्दस्य कीदृशी गतिः स्यात् इति किञ्चित् चिन्तयन्तु। का गतिः इति तु अस्माकं स्पष्टमस्ति। अदूरविप्रकर्षेण तु कथञ्चित् प्रतिपादनम् इहापि समानम्। इक्षुक्षीरगुडादीनां मधुररसभेदः शब्देन वक्तुं शक्यते वा इत्युक्ते कथञ्चित् वक्तुं शक्यते। वाचकं पदं नास्ति, शक्तं पदं नास्ति चेदपि कथञ्चित् वाक्यं निर्माय लक्षणान् स्वीकृत्य कथञ्चित् निरूपयितुं शक्यते। तर्हि वयमपि ब्रह्म तथैव निरूपयितुं शक्नुमः। कथञ्चित् कथञ्चित् इत्यस्य को अभिप्रायः इत्युक्ते शक्त्या वृत्त्या न अन्यां काञ्चित् प्रक्रियाम् आश्रित्य, तदेव सूचयन्ति अदूरविप्रकर्षेण। विप्रकर्षस्तु अस्ति, किन्तु अत्यन्तदूरविप्रकर्षः नास्ति, साक्षात् सम्बन्धः शक्यार्थेन सह शक्यसाक्षात् सम्बन्धः लक्षणः इति उच्यते खलु, शक्यसम्बन्धः लक्षणः इति उच्यते खलु। तर्हि बहुदूरं गत्वा अत्यन्तं विप्रकर्षेण न बोधयामः, अदूरविप्रकर्षेण लक्षणया इति अर्थः। लक्षणा नाम शक्यसम्बन्धः। इदानीं ब्रह्मणि ये ये धर्माः भवेयुः इति अस्माभिः चिन्त्यते, तद्वाचकं किञ्चित् पदम् अस्ति, तत्तत् पदं किं करोति, लक्षणया विशेष्यपर्यन्तं बोधं जनयति इति स्वीकुर्मः। अदूरविप्रकर्षेण लक्षणया इति यावत्। अदूरविप्रकर्षेण तु कथञ्चित् प्रतिपादनम् इहापि समानं। यथा मधुररसभेदः कथञ्चित् वाक्येन लक्षणया वा निरूपयितुं शक्यते, तद्वत् ब्रह्मप्रतिपादनम् अस्माभिरपि इमं मार्गम् आश्रित्यैव कर्तुं शक्यते। कः सः मार्गः, कथम् इति एकः प्रश्नः। तदर्थम् इतः परं निरूपणं चलति। तत्त्वमसि वाक्यार्थः। त्वं पदार्थो हि प्रमाता इदमस्माभिः ज्ञायते। तत्त्वमसि इत्यत्र त्वं पदार्थः प्रमाता इत्युक्ते अल्पज्ञत्व एतद्देश एतत्कालावच्छिन्नं चैतन्यम् इति यावत्, अन्तःकरणावच्छिन्नं चैतन्यं। त्वं पदार्थः हि प्रमाता। सः किं करोति, प्रमाता किं करोति, प्रमाणाधीनतया प्रमित्या प्रमेयं घटादि व्याप्नोति इति अविद्याविलसितम्। प्रमाता किं करोति, प्रमाणेन प्रमाम् उत्पाद्य प्रमेयं घटादिकं विषयीकरोति इत्युक्ते प्रमा विषयीकरोति, अयं प्रमाता तद्विषयं व्याप्नोति इत्यर्थः। इति अविद्याविलसितम्। अविद्याविलसितम् इत्युक्ते आविद्यक किं किमुच्यते, व्यावहारिकी इयं प्रक्रिया, पारमार्थिक प्रक्रिया नास्ति इयम्। इदं तु अस्माभिः वेदान्तपरिभाषादि पठनावसरे अपि चिन्तितम् एव अस्ति। इयं सर्वापि ज्ञानोत्पत्तिप्रक्रिया या वर्तते सा व्यावहारिकी वर्तते, पारमार्थिकी प्रक्रिया नास्ति। सर्वमपि इदम् अविद्याकार्यम्। त्वं पदार्थो हि प्रमाता प्रमाणाधीनया प्रमित्या प्रमेयं घटादि व्याप्नोति इति अविद्याविलसितम्। इदानीं पङ्क्तौ किञ्चित् शोधनम् इत्युक्ते स्पेस् न भवेत्। तदस्य अविषयीभूत उदासीन
तत्पदार्थ प्रत्यगात्म सामानाधिकरण्येन प्रमातृत्व अभावात् तन्निवृत्तौ प्रमाणादयः तिस्रो विधाः निवर्तन्ते। अस्याः पंक्तेः अर्थः ज्ञातव्यः चेत् अग्रिमपङ्क्त्या यत् उदाहरणमुक्तं तत् प्रथमतः ज्ञातव्यम्। न हि पक्तुः अवस्तुत्वे पाक्य पाक पचनानि वस्तु सन्ति भवितुम् अर्हन्ति इति। कश्चित् पक्ता वर्तते, पाक्यं किञ्चित् वर्तते, पाकस्य कर्म तण्डुलादिकं, पाकः इत्युक्ते क्रिया, पचनम् इत्युक्ते पाकस्य साधनं, चतुष्टयम् अपेक्षितं। पक्ता, पाक्यं, पाकः, पचनं। किन्तु पक्ता यदि नास्ति तर्हि पाक्यं पाकः पचनं वा भवितुम् अर्हति वा? पक्तुः अवस्तुत्वे पाक्य पाक पचनानि वस्तु सन्ति भवितुम् अर्हन्ति वा? न भवितुम् अर्हन्ति। एवमेव प्रमातृत्वेन प्रसिद्धो यः तस्य प्रमातृत्वम् अपगतं चेत् प्रमाणं प्रमेयं प्रमा इति किञ्चित् अवशिष्यते वा? नैव अवशिष्यते इति आशयः। पक्तुः अभावे यथा पाक्य पाक पचनानि न भवन्ति, एवमेव प्रमातुः अभावे प्रमा नास्ति, प्रमाणं नास्ति, प्रमेयं च नास्ति। प्रमातृत्वम् अपगच्छति इति कथं? तत्त्वमस्यादि वाक्यार्थ तत्त्वज्ञानं यदा जायते तदानीं प्रमातृत्वम् अपगच्छति इति वेदान्त सिद्धान्तः। तदनुसारेण इतः परं पङ्क्तिसमन्वयं कुर्वन्तु, पश्यामः। तद् अस्य इत्युक्ते प्रमातुः अविषयीभूत, ज्ञान अविषयीभूत, उदासीन तत्पदार्थ प्रत्यगात्म सामानाधिकरण्येन, तत्त्वमसि इति पदयोः सामानाधिकरण्यमस्ति, लक्षणया तत्र विशेषणांश परित्यागः क्रियते, अतः ऐक्यं सिद्ध्यति इति सर्वा प्रक्रिया अत्र अनुसन्धेया। अस्य अविषयीभूत उदासीन तत्पदार्थ प्रत्यगात्म सामानाधिकरण्येन प्रमातृत्व अभावात् तन्निवृत्तौ, प्रमातृत्वं यदा निवर्तते तदा प्रमाणादयः तिस्रः विधाः निवर्तन्ते। न हि पक्तुः अवस्तुत्वे पाक्य पाक पचनानि वस्तु सन्ति भवितुम् अर्हन्ति। तथा हि अयमेकः क्लिष्टः श्लोकः वर्तते। कुत्रत्यः अयं श्लोकः इति न ज्ञायते, किन्तु तत्त्वमसि वाक्यार्थ वर्णनार्थमेव अयं श्लोकः गृहीतः। पश्यन्तु, तथा हि विगलितपरावृत्त्यर्थत्वं पदस्य तदस्तदा त्वमिति हि पदेन एकार्थत्वे त्वमित्यपि यत्पदं तदपि च तदागत्वैकार्थ्यं विशुद्धचिदात्मतां त्यजति सकलान् कर्तृत्वादीन् पदार्थमलान् निजान् इति आन्तरश्लोकः। श्लोकस्य अर्थः ज्ञातव्यः चेत् किञ्चित् सर्कस् कर्तव्यमस्ति। यद्यत् सुलभं तदादौ वदामि, यत् क्लिष्टं तद् भवद्भिः अवगन्तुं शक्यते एव, इदं क्लिष्टमिति। आदौ अन्तिमं भागं पश्यन्तु। सकलान् कर्तृत्वादीन् पदार्थमलान् निजान् त्यजति, इदं स्पष्टं। यत् तत्पदार्थस्य विशेषणत्वेन यो यः अंशः प्रविष्टः अस्ति, त्वं पदार्थस्य विशेषणत्वेन यो यः अंशः प्रविष्टः अस्ति, सः सर्वोऽपि पदार्थं मलपदेन विवक्षितः अस्ति। निजान् पदार्थं मलान् कर्तृत्वादीन् सकलान् त्यजति। इदानीं बहु वर्णनीयमिति नास्ति। त्वं पदस्य कोऽर्थः अल्पज्ञत्वावच्छिन्नं चैतन्यम् अर्थः, तत्पदस्य कोऽर्थः सर्वज्ञत्वावच्छिन्नं चैतन्यम् इत्यर्थः। एते सर्वेपि पदार्थाः अस्माकं प्रसिद्धाः एव। तत्र चैतन्यं यद्वर्तते सः विशेष्यं भवति, तत् चैतन्यं विशेष्यत्वेन प्रतीयते इति स्थितिः। विशेषणानि कर्तृत्वादीनि, सर्वज्ञत्वम्, अल्पज्ञत्वं, कर्तृत्वं, भोक्तृत्वं, जगत्कारणत्वम्, एतत् सर्वं विशेषणत्वेन प्रविष्टमस्ति। जगत्कारणत्वम् इति तत्पदार्थस्य विशेषणत्वेन प्रविष्टं, कर्तृत्वम् इति त्वं पदार्थस्य विशेषणत्वेन प्रविष्टं, विशेषणत्वेन उपस्थितं सर्वं पदार्थमलशब्देन विवक्षितमस्ति। तर्हि यदा अविद्या निवर्तते तदा, यदा तत्त्वमस्यादि वाक्यार्थबोधो जायते, अविद्या च निवर्तते, तदानीं किं भवति इत्युक्ते निजान् सकलान् कर्तृत्वादीन् पदार्थमलान् त्यजति। एतावतः अर्थः अवगतः। कदा त्यजति, कदा त्यजति इति ज्ञातव्यं। विशुद्धचिदात्मतां गत्वा। इदानीं पश्यन्तु, अत्र आदौ केषाञ्चित् पदानाम् अर्थः ज्ञातव्यः अस्ति।
तदः पदस्य इति वर्तते। तदः पदस्य तत् त्वम् असि इत्यत्र तत् इति यत् पदमस्ति तस्य पदस्य तदः पदस्य तदः तदः इति तत्पदं गृहीत्वा षष्ठी विभक्तिः कृता। तदः पदस्य इत्युक्ते तत्पदस्य विगलितपरावृत्त्यर्थत्वं। तत्पदस्य मुख्यार्थः कः? जगत्कारणत्वविशिष्टं चैतन्यम् इत्यर्थः। पश्यन्तु, अहं तत्र समासं वदामि, विग्रहवाक्यं कीदृशमस्ति इति वदामि। विगलिता पराक्त्वेन वृत्तिः वर्तनं यस्य सः विगलितपरावृत्तिः तत्पदार्थः। कदा इदानीं सामान्यतः जगत्कारणत्वम् इति धर्मः विवक्षितः चेत् प्रत्यगात्मत्वं न विवक्षितं। केवलं चैतन्यम् इति उच्यते चेत् एकः अर्थः अस्ति, किन्तु तत्पदार्थस्य शक्यार्थः सर्वोऽपि स्वीकरणीयः चेत् जगत्कारणत्व विशिष्टं चैतन्यम् इत्यर्थः। अयम् अर्थः स्वीक्रियते चेत् अयं यः तत्पदार्थः अस्ति सः प्रत्यक्त्वम् अनापन्नः वर्तते। अयं पराग वृत्तिः वर्तते। अन्यत्र विद्यमानः धर्मः अनेन विवक्षितः अस्ति, किन्तु यदा विगलित परावृत्तिः भवति इत्युक्ते प्रत्यक्त्वम् आपन्नो भवति। कदा आपन्नो भवति इत्युक्ते विशेषण त्यागं कृत्वैव तादृशः अर्थः सिद्ध्यति इति अभिप्रायः। तदः पदस्य विगलित परावृत्त्यर्थत्वं यदा तदा त्वमिति हि पदेन एकार्थत्वे, यावत्पर्यन्तं विशेषणं सर्वं तत्र अस्ति तावत्पर्यन्तं द्वयोः पदयोः अर्थः समानो न भवति। तर्हि द्वयोः पदयोः ऐकार्थ्यं कदा भवति? विशेषणत्यागः क्रियते चेत्। विशेषणत्यागः क्रियते इति बोधयितुम् एव विगलितपरावृत्त्यर्थत्वम् इति पदं स्थापितं। यावत्पर्यन्तं विशेषणानि सन्ति तावत्पर्यन्तं परावृत्त्यर्थत्वमेव वर्तते। तत् कदा विगलितं भवति? ऐकार्थ्यं विवक्षितं चेत्। ऐकार्थ्यं कदा भवति इत्युक्ते विशेषणानां त्यागः क्रियते चेत्। इदानीम् एतावद् अवगतं चेत् अग्रे अवगन्तुं शक्यते। तदः पदस्य तदा विगलितपरावृत्त्यर्थत्वं भवति। कदा? त्वमिति हि पदेन एकार्थत्वे सति। अस्तु, त्वमिति पदेन तत्पदस्य एकार्थत्वं यदा अस्ति इत्युक्ते विशेषणादि त्यागं कृत्वा अस्ति, तदानीं त्वमित्यपि यत्पदं तदपि तदा गत्वा ऐकार्थ्यं। सः एकः अर्थः कः? विशुद्धचिदात्मता। तत्पदं त्वं पदस्य अर्थे तत्पदस्य त्वं पदस्य च एकः अर्थः भवेत्। सः कः अर्थः? विशुद्धचिदात्मता। किन्तु अयम् अर्थः कदा भवति? यदा विगलितपरावृत्त्यर्थत्वं भवति, तदा एव भवति इति स्थितिः। तदः पदस्य त्वमिति पदेन एकार्थत्वं, त्वम् इति पदस्य तत्पदेन सह ऐकार्थ्यं कदा भवति? विगलितपरावृत्त्यर्थत्वम् अस्ति चेत्। तदानीं कः सः एकः अर्थः? विशुद्धचिदात्मता। तर्हि एतादृशम् ऐकार्थ्यं गत्वा इदं सर्वं त्यजति। किं त्यजति? सकलान् कर्तृत्वादीन् पदार्थमलान् निजान् त्यजति इति आन्तरश्लोकः। आन्तरश्लोकः इत्युक्ते मध्यश्लोकः। मध्यश्लोकः इत्यस्यापि को अर्थः? तात्पर्यम् अत्रैव निहितं वर्तते इत्यर्थः। तत्र अध्यासभाष्ये आदौ उपक्रम परामर्श उपसंहारैः इति एकं वचनम् आगतमासीत्। परामर्शः नाम मध्ये निर्देशः। उपक्रमे यत् निर्दिष्टं तत्र तात्पर्यं वर्तते इति उच्यते, उपसंहारे यत् निर्दिष्टं तत्रापि तात्पर्यं वर्तते इति उच्यते। एवमेव मध्ये निर्देशः अस्ति चेदपि तात्पर्यग्राहकं लिङ्गमेव तद्भवति इति ज्ञातव्यम्। पश्यन्तु, पुनरपि एतद्विषये महान् यत्नः कर्तव्यः अस्ति। अग्रिमे पाठे इतोपि अस्य श्लोकस्य सम्यक् अर्थं वक्तुम् अहं प्रयासं करोमि। इदानीं यावत् ज्ञातं तावत् गृहीत्वा अद्य समापयामः। तथा हि विगलितपरावृत्त्यर्थत्वं पदस्य तदस्तदा त्वमिति हि पदेनैकार्थत्वे त्वमित्यपि यत्पदं तदपि च तदा गत्वैकार्थ्यं विशुद्धात्मतां त्यजति सकलान् कर्तृत्वादीन् पदार्थमलान् निजान् इति आन्तरश्लोकः।
अत्रैव अर्थे श्रुतिः उदाहरति इममेव अर्थं बोधयितुं प्रमाणत्वेन श्रुतिः उदाहरति तथा च शास्त्रं यस्यामतं तस्य मतं मतं यस्य न वेदसः अविज्ञातं विजानतां विज्ञातम् अविजानताम् इति प्रकृतम् उपसंहरति अतः अविद्याकल्पित संसारित्व निवर्तनेन नित्यमुक्तात्मस्वरूप समर्पणात् न मोक्षस्य अनित्यत्व दोषः इति एकः घट्टः समाप्तः। इतः परम् अन्यः घट्टः आरभ्यते। श्वः सायंकाले कक्ष्या न भवति, परश्वः इत्युक्ते गुरुवासरे सायंकाले अग्रिमं विचारं पश्यामः। यदि प्रश्नाः सन्ति तर्हि अवश्यं पृच्छन्तु। नमो नमः आचार्यः। नमस्ते। तत्र सुवर्णभार्यम् इति वर्तते, तत्र किमपि नावगतं मया। एवं वदामि। सुवर्णं भार्यं पूर्णं वाक्यम् एवं वर्तते, तस्मात् सुवर्णं हिरण्यं भार्यम् इति। भार्यम् इत्युक्ते धर्तव्यम् इत्यर्थः। सुवर्णं धर्तव्यम् इत्युक्ते सुवर्णस्य धारणम् अनेन वाक्येन विधीयते। तत् धार्यं वा भार्यं वा? अत्र तु भार्यम् इत्युक्ते तस्य अर्थः धारणं कर्तव्यमिति। पदं तु भार्यम् इत्येव, किन्तु अर्थः धारणं कर्तव्यमिति। सुवर्णं भार्यम् इति वाक्यमस्ति। अर्थस्तु अनेन वाक्येन किं विधीयते इत्युक्ते सुवर्णस्य धारणं विधीयते। इदानीं धारणम् इति यत् कर्म तत् प्रधानकर्म वा गुणकर्म वा? प्रधानकर्म इत्यस्य कोऽर्थः सुवर्णस्य धारणम् इति एकं कर्म, तत् क्रियते चेत् अपूर्वद्वारा फलं निष्पद्यते इति प्रधानकर्म इति पक्षे एतादृशः अर्थः पर्यवस्यति। यदि इदं गुणकर्म तर्हि किं भवति इत्युक्ते सुवर्णस्य धारणं क्रियते चेत् सुवर्णं संस्कृतं भवति, तच्च सुवर्णम् अन्यत्र विनियुज्यते इत्युक्ते अन्यत्र विनियोक्ष्यमाणस्य संस्कारार्थं धारणाख्यम् एकं गुणकर्म विधीयते। तर्हि एतादृशम् अर्थद्वयम् अत्र स्वीकर्तुं शक्यते। प्रधानं कर्म इत्युक्ते सुवर्णधारणेन अपूर्वं जायते, ततश्च फलं निष्पद्यते। गुणकर्म इत्युक्ते सुवर्णस्य धारणं क्रियते चेत् सुवर्णं संस्कृतं भवति, सुवर्णे संस्कारः कश्चित् जायते, संस्कृतं तत् सुवर्णम् अन्यत्र अंगत्वेन विनियुज्यते इति अभिप्रायः। कः अर्थः स्वीक्रियताम् इत्युक्ते मीमांसकाः वदन्ति सुवर्णं भार्यम् इति वाक्यविहितं यत् कर्म वर्तते तत् प्रधानकर्म एव, गुणकर्म न। किमर्थं? तत्र अग्रे सुवर्णस्य अग्रे अंगत्वेन विनियोगः कुत्रापि नास्ति। यदि अग्रे विनियोक्ष्यते तर्हि तस्य संस्कारः अपेक्षितः। तदर्थं सुवर्णं भार्यम् इति वाक्यविहितं कर्म संस्कारकर्म इति वक्तुं शक्येत, किन्तु तथा नास्ति। अतः तत्र प्रधानकर्म इत्येव स्वीकृतम्, अपूर्वविषयत्वात् स्तुतशस्त्रवत् इति स्थितिः। आचार्यः, अत्र सुवर्णस्य केनचित् आभरणरूपेण धारणम् इति वा अर्थः? तत्र कुण्डलधारणम् इत्यादिवत् अथवा तत्तु इदानीं प्रकरणम् आलोचनीयम् इत्युक्ते प्रयोगः परिशीलनीयः। इदं कस्मिन् प्रकरणे वर्तते, कुत्रत्यं वाक्यं, शुद्धः मीमांसकः अस्य उत्तरं वक्तुं शक्नुयात्। अस्तु, अन्यः प्रश्नः। आत्मनः कर्तृत्वं नास्ति इति वयं सर्वे जानीमः, किन्तु अत्र पाठावसरे आत्मनः कर्तृत्वं सर्वत्रापि न भवति इति उक्तं, लौकिककर्मणि वा अथवा वैदिककर्मणि वा इति। किन्तु आत्मा यदा यदा करोति वैदिकं वा लौकिकं वा कर्म, स एव कर्ता भवति खलु। अतः वैदिककर्मण्येव तस्य कर्तृत्वं भवति, लौकिककर्मणि न कर्तृत्वं भवति इति कथं वक्तुं शक्यते इति प्रश्नः तदानीमेव जातः, अतः पृष्टम्। एवम् अहं पुनः वदामि, वस्तुतः आत्मनः लौकिके कर्मणि कर्तृत्वं नास्ति इति मया न उक्तं। मम किं विवक्षितमस्ति इत्युक्ते आत्मनः अव्यभिचरितक्रतुसम्बन्धो नास्ति इति। इत्युक्ते
क्रतावेव कर्तृत्वेन आत्मा अंगं भवति इति नास्ति। लौकिकक्रियानिरूपितं कर्तृत्वम् अपि आत्मनि अस्ति किल। तर्हि अव्यभिचरितक्रतुसम्बन्धः आत्मनो नास्ति इति एतावदेव विवक्षितम्। इत्युक्ते लौकिकक्रियां प्रत्यपि आत्मा कर्ता भवति, जुहुः तथा न। जुह्वा इत्युक्ते तदेकं पात्रं वर्तते, तद् यज्ञे एव उपयुज्यते, अन्यत्र तस्य उपयोगो नास्त्येव। तर्हि अव्यभिचरितक्रतुसम्बन्धः जुह्वाः वर्तते, आत्मनस्तु नास्ति इति मम विवक्षा अस्ति तत्र। अस्तु अस्तु, किन्तु जुहु इति पात्रविशेषस्य सर्वेष्वपि यज्ञकर्मणि कर्मसु तस्य पात्रविशेषस्य उपयोगः अस्त्येव किल। एवम् अव्यभिचरितक्रतुसम्बन्धः अस्ति एव। एवम् आत्मनः अपि सर्वत्रापि कर्मणि तस्य कर्तृत्वम् अस्त्येव इति तदानीम् अतएव मम प्रश्नः तत्र। उभयत्र सामान्यं धर्मं पश्यामः इति न इदानीं भवन्तः किं पृच्छन्ति इत्युक्ते जुह्वाः सर्वेषु यज्ञेषु यथा विनियोगः अस्ति तद्वद् आत्मनः अपि अस्ति एव खलु इति। सत्यम्, आत्मनः अस्ति, किन्तु अन्यत्रापि अस्ति खलु। अन्यत्र अस्ति चेत् अव्यभिचरितक्रतुसम्बन्धः कथम्? अव्यभिचरितक्रतुसम्बन्धः इत्युक्ते नियमेन क्रतुना सह एव सम्बन्धो भवेत्, अन्यत्र सम्बन्धो न भवेत्। किन्तु आत्मनस्तु अन्यत्रापि सम्बन्धः अस्ति इति। अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्तायस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्।